नामलिङ्गानुशासनं नाम अमरकोशः तत्र प्रथमं काण्डं मङ्गलाचरणं यस्य ज्ञानदया सिन्धोरगाधस्य अनघागुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च प्रस्तावना समाहृत्यान्यतन्त्राणि सङ्क्षिप्तैः प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम् परिभाषा प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित् स्त्रीपुं नपुंसकं ज्ञेयं तद्विशेषविधेः क्वचित् भेदाख्यानाय न द्वन्द्वो नैकशेषो न सङ्करः कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमादृते त्रिलिङ्ग्यां त्रिष्विति पदं मिथुनेति द्वयोरिति निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिनपूर्वभात् स्वर्गवर्गः स्वर्ग नामानि स्वरव्ययं स्वर्गनाकत्रिदिवस्त्रितशारयाः सुरलोकोऽद्यौ दिवो द्वे स्त्रियां क्लीबे त्रिविष्टपम् तत्र देवता नामानि अमरा निर्जरा देवास्त्रिदशा विबुधाः सुराः सुपर्वाणः सुमनसस्त्रिदिवेशादिवौकसः आदितेयादिविशदो लेखा अदितिनन्दनाः आदित्यानुभवो स्वप्ना अमर्त्या अमृतान्धसः बर्हिर्मुखा क्रतुभुजो गीर्वाणादानवारयः वृन्दारका दैवतानि पुंसि वा देवता स्त्रियाम् तत्र गणदेवता नामानि आदित्यविश्ववसवस्तुषिता भास्वरानिलाः महाराजिकसाध्याश्च रुद्राश्च गणदेवताः तत्र देवयोनयः विद्याधराप्सरो यक्षरक्षो गन्धर्वकिन्नराः पिशाचो गुह्यकः सिद्धो भूतो मी देवयोनयः